वसुदेवसुतं देवं कंसचानूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। जगद्गुरुं श्रीकृष्णं नत्वा अद्यतन वर्गस्य प्रारम्भं कुर्मः। पूर्वस्मिन् वर्गे वयं कालिदासस्य उपमालङ्कारश्लोकान् दृष्टवन्तः। उपमा कालिदासस्य इति वचनं कथं तथ्यमस्ति इति निरूपयितुं रघुवंशमहाकाव्यात् कुमारसम्भवमहाकाव्यात् च श्लोकान् स्वीकृत्य वयम् उपमालङ्कार प्रयोगः कालिदासेन कथं कृतः इति दृष्टवन्तः। वर्गस्य प्रारम्भे एव अहम् उक्तवान्, भगवद्गीता श्लोकेषु अपि उपमालङ्कारस्य प्रयोगः कृतः इति एकम् उदाहरणमपि प्रदर्शितवान्। वासांसि जीर्णानि यथा विहाय इति श्लोकः, तत्र कथम् उपमालङ्कारः इति पूर्वस्मिन् वर्गे वयं चिन्तितवन्तः। अस्मिन् वर्गे भगवद्गीतायाम् उपमालङ्कारस्य प्रयोगः कथम् अस्ति इति। यद्यपि भगवद्गीतायां विद्यमानाः श्लोकाः अर्थगाम्भीर्ययुक्ताः सन्ति, तथापि मध्ये मध्ये विशिष्य उपमालङ्कारस्य प्रयोगः कृतः अस्ति। उपमालङ्कारद्वारा यः आशयः अस्ति तस्य आशयस्य प्रतिपादनं सरलं भवेत् इति मत्वा भगवान् उपमालङ्कारस्य प्रयोगं कृतवान् स्यात्। अतः अद्य अस्मिन् वर्गे भगवद्गीतायां विद्यमान श्लोकेषु यत्र उपमालङ्कार प्रयोगः अस्ति तान् श्लोकान् यथासमयं पश्यामः। प्रथमः श्लोकः, यदा संहरते चायं कूर्मोऽङ्गानीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता। भगवान श्री कृष्णः योगीश्वराणां विषये वदति। यः योगी अस्ति तस्य मनः चित्तं तस्य प्रज्ञा दृढ़ा प्रतिष्ठिता भवति इति।
तस्य प्रज्ञा प्रतिष्ठिता। कथं योगी किं करोति, कथं सः प्रज्ञां सम्यक् प्रतिष्ठापयति इति यदा कथयति भगवान् श्रीकृष्णः, तस्य प्रधानं कार्यमस्ति इन्द्रियाणि संहरते। नियन्त्रणं करोति। कारणम् इन्द्रियाणि किं कुर्वन्ति, विषयान् प्रति गच्छन्ति। यदा सुगन्धः गच्छति झटिति अस्माकं नासिका किं करोति, सुगन्धस्य पृष्ठतः गच्छति, मनः एवं गच्छति। एवं एकम् एकम् इन्द्रियं, प्रत्येकम् इन्द्रियमपि विषयं प्रति गच्छति। किन्तु योगी किं करोति, विषयात् इन्द्रियाणां निग्रहणं करोति। इन्द्रियार्थेभ्यः इन्द्रियाणि संहरते योगी। योगी इंद्रियाणि संहरते। नाम इंद्रियाणि बहिः गच्छन्ति, स्वेच्छया गच्छन्ति, किन्तु योगी किं करोति, सर्वाणि इंद्रियाणि स्ववशम् आनयति। नाम इंद्रिय निग्रहणं करोति। अतः यः योगी स्वकीय इंद्रियाणां निग्रहणं करोति तस्य योगिनः प्रज्ञा प्रतिष्ठिता भवति इति विवक्षितार्थः अस्ति। भगवतः वाक्यम् अथवा इच्छा आशयः एषः। इंद्रिय निग्रहद्वारा प्रज्ञा प्रतिष्ठिता भवति। यद्यपि अर्थः स्पष्टः अस्ति, तथापि इतोपि स्पष्टताम् आनेतुं भगवान् एकम् उदाहरणं ददाति। उदाहरणं किं? कूर्मः अंगानि इव सर्वशः। कूर्मः संहरते। कानि संहरते? इंद्रियाणि अथवा अंगानि। अत्र स्वकीय अंगानि कूर्मः संहरते, अन्तः स्वीकरोति। यथा आपत् भवति, कष्टम् इति चिन्तयति कूर्मः, स्वकीय रक्षणार्थं बहिः विद्यमानानि स्वकीय अंगानि स्ववशं नाम अन्तः स्वीकरोति, तदेव संहरते। यथा कूर्मः अंगानि संहरते तथा योगी इंद्रियाणि संहरते। एवं बहु सरल उदाहरणेन, सरलं नाम सामान्यः अपि अर्थम् अवगच्छति, तात्पर्यम् अवगच्छति। तथा
भगवान् एकम् उदाहरणं दत्तवान् अस्ति। अतः यदि उपमालङ्कारदृष्ट्या पश्यामः, उपमेयं किम्? अत्र योगी योगी किं करोति? इन्द्रियाणि संहरते। योगी इन्द्रियाणि संहरते। उपमानं किं? कूर्मः। कूर्मः किं करोति? अंगानि संहरते। अतः उपमेयं योगी, उपमानं कूर्मः। सादृश्यं किं? समानधर्मः कः इत्युक्ते संहरते। तदेव सादृश्यमस्ति। इव इति उपमावाचकम्। अतः उपमेयम्, उपमानं, सादृश्यम्, उपमावाचकम् इति अंशचतुष्टयमपि अस्ति। अत्र पूर्णोपमा इति। योगी इंद्रियाणि स्ववशं करोति। कूर्मः स्व अंगानि स्ववशं आत्मवशं करोति। किमर्थं? रक्षणार्थम्। अतः इंद्रियाणां निग्रहणं यदा भवति आत्मरक्षणं भवति। तदर्थम् उदाहरणम् इंद्रियाणां स्थाने अंगानि। कूर्मस्य अंगानि सन्ति। स्वकीय रक्षणार्थम्, आत्मरक्षणार्थं बहिः विद्यमानानि अंगानि आत्मवशं करोति, अन्तः स्वीकरोति। तदेव संहरते। अतः अत्र उपमालङ्कारः इति अयं ज्ञातवन्तः। अग्रिम श्लोके पश्यामः। वायुः उपमानरूपेण स्वीकृत्य स्वविषयं प्रतिपादयति भगवान् श्रीकृष्णः। तत् पूर्वं कूर्मोऽङ्गानि इव सर्वशः इति उदाहरणं भगवद्गीतायाम् अस्ति। एवमेव तिरुक्कुरळ् मध्ये समानम् उदाहरणं तिरुवळ्ळुवर् महाशयेन दत्तम् अस्ति। ஒருமையுள் ஆமை போல் ஐந்தடக்கல் ஆற்றின் எழுமையும் ஏமாப்புடைத்து इति। ஆமை போல் ஐந்தடக்கல் इति। आमै नाम कूर्मः, अडक्कल नाम संहरते। यथा कूर्मः अंगानि संहरते इति अस्ति समानम्। अतः यः आत्म इन्द्रियाणां निग्रहणं करोति तद् तस्य रक्षणं करोति। तदेव तिरुकुरळ् श्लोकस्यापि अर्थः। अत्र ग्रन्थेषु, संस्कृतग्रन्थेषु इति न, तमिळ् ग्रन्थेषु अपि कूर्मः अंगानि संहरते इति विषयः प्रसिद्धः अस्ति। तिरुकुरळ् मध्येपि धार्मिकग्रन्थः अस्ति तिरुकुरळ्, तत्रापि समान उदाहरणं दत्तमस्ति। आमै पोल् ऐन्दडक्कल् इति। इदानीम् अग्रिम श्लोकं प्रति गच्छामः। संचलं हि मनः कृष्ण प्रमाथि बलवदृढं तस्याहं निग्रहं मन्ये वायोरिव दुष्करम्। चंचलं
हि मनः कृष्ण प्रमाथि बलवत् दृढम् तस्य अहं निग्रहं मन्ये वायोः इव दुष्करम्। अतीव सरल पदैः युक्तः श्लोकः अस्ति। भगवन्तं वदति अर्जुनः, हे कृष्ण अहं मन्ये, अहं चिन्तयामि। अहं किं चिन्तयामि? मनः चंचल स्वभावः, स्वभावयुक्तम् अस्ति मनः। चंचलम् एकं विशेषणम् अस्ति। अनन्तरं बलवत् दृढं प्रमाथि। मनः इति पदस्य विशेषणपदानि प्रयुक्तानि। चंचलं, प्रमाथि, बलवत्, दृढम्। चांचल्य स्वभावः अस्ति मनसः, अतः चंचलं मनः। प्रमाथि, प्रमथनं करोति, अन्तः एव मथनं करोति। अनन्तरं बलवत्, बलयुक्तम् अस्ति। दृढं, दृढस्वभावः अपि अस्ति। तादृश स्वभाव युक्तः अथवा युक्तं मनः, तस्य निग्रहणं बहु कठिनं। तस्य मनसः निग्रहं, नियन्त्रणं सुदुष्करम्, अत्यन्तं कठिनं। चंचलं, प्रमाथि, बलवत्, दृढं मनः अस्ति। अतः तस्य निग्रहं सुदुष्करम् अस्ति इति अहं मन्ये। अतः मनसः निग्रहम् अतीव कठिनम् इति चिन्तयामि। तत्र एकम् उदाहरणं ददाति। वायोः इव, तस्य नाम मनसः, मनसः निग्रहं सुदुष्करम् इति उपमेय संबंधं वाक्यम्। तस्य उपमान संबंधं वाक्यं किम्? वायोः निग्रहं सुदुष्करम्। कथं? वयं जानीमः एव वायोः स्वभावः कः इति। चंचलं, सर्वथा चलति एव, चंचलः अस्ति वायुः। अतः मनः इत्यस्य यानि विशेषणानि प्रयुक्तानि तानि सर्वाणि वायुपदस्यापि संबंधः भवति। तत्रापि अन्वयः भवति। पदानाम् अन्वयः, विशेषणपदानाम् अन्वयः। मनः इति पदस्य विशेषणपदानि, तेषाम् अन्वयः वायुः इति पदस्यापि भवति। नाम द्वयोः सम्बन्धः अस्ति।
नो चेत् कथम् उपमानरूपेण उदाहरणरूपेण दातुं शक्नोति। अतः सम्बन्धः अस्ति। अतः वायुः अपि चञ्चलयुक्तः, तस्य स्वभावः चाञ्चल्यम् अस्ति, प्रमथनं करोति, बलवत् अस्ति, दृढः अपि अस्ति। बलवान् वायुः, दृढः वायुः अस्ति। अतः वायोः नियन्त्रणं वयं जानीमः एव। यदा झञ्झावातः भवति, सुनामी सदृश आपत्कालेषु प्रकृतिकोप प्रदर्शन संदर्भे वयं जानीमः, प्रत्यक्षं वयं दृष्टवन्तः एव। तदा तदा केवलं भारते, अन्येषु राज्येषु देशेषु अपि तथा तथा दूरदर्शनद्वारा वयं पश्यामः एव, कथं झञ्झावातः वाति सर्वं नयति, दृढतया निर्मितं भवनमपि सुलभतया नयति, पातयति। तत्सर्वं वयं दृष्टवन्तः। कारणं किं? तस्य शक्तिः, वायोः शक्तिः। अतः यदि वयं प्रत्यक्षरूपेण वायोः शक्तिं दृष्टवन्तः, ज्ञातवन्तः, किन्तु मनसः शक्तिं वयं साक्षात् न दृष्टवन्तः, किन्तु अनुभोक्तुं शक्नुमः। अतः अत्र उदाहरणरूपेण मनः कीदृशम् अस्ति, तस्य निग्रहणं बहु कठिनं। कथमिव? वायुः इव। वायुः यथा वाति, वेगेन वाति, वृक्षाणां भवनानां यद्यपि दृढरूपेण तिष्ठन्ति इति वस्तूनि सन्ति, तानि वस्तूनि सर्वाणि पातयति वायुः। तादृश दृढः बलवान् अस्ति वायुः, प्रमथनं करोति वायुः। एवमेव मनः अपि अस्ति। अतः मनसः निग्रहं सुदुष्करम्। उपमेयं मनसः उपमानं वायोः, सादृश्यं निग्रहं सुदुष्करम्। उपमावाचकम् इव, वायोः इव। अतः मनः उपमेयं, वायुः उपमानं, निग्रहं सुदुष्करं, सादृश्यम् उपमावाचकम् इव। अतः अत्र वायुसम्बन्ध उदाहरणं दत्तवान्। अन्यस्थाने अपि वायुम् आश्रित्य अथवा वायुमेव उदाहरणरूपेण प्रदर्शयति। श्लोकं पश्यामः। यथाकाशस्थितो नित्यं वायुः सर्वत्र गो महान्, तथा सर्वाणि भूतानि मत्स्थानीति उपधारय। यथा आकाशस्थितः नित्यं वायुः सर्वत्र गः महान्, तथा सर्वाणि भूतानि मत्स्थानि इति उपधारय। अत्र भगवान् वदति, सर्वाणि भूतानि मयि तिष्ठन्ति।
मय्येव सन्ति। मत्स्थानि इति उपधारय अवगच्छ। हे अर्जुन, भवान् अवगच्छतु, सर्वाणि भूतानि मयि एव सन्ति, मत्स्थानि। अतः बहिः भवान् पश्यति, किन्तु अहं सर्वव्यापी अस्मि, सर्वाणि अपि मयि सन्ति। कथमिव? उदाहरणं ददाति, वायुः इव। कीदृशः अस्ति? शक्तियुक्तः महान् वायुः इव। वायुः सर्वथा नित्यं आकाशस्थितः। वायुः आकाशे तिष्ठति। तस्य स्थितिः कुत्र? आकाशे। यथा आकाशस्थितः अस्ति सर्वत्र गः वायुः, तथा सर्वाणि भूतानि मयि सन्ति, मत्स्थानि इति उपधारय। वायुः सर्वत्र गः, चञ्चलम् इति पूर्वं दृष्टवन्तः किल? सर्वत्र चलति, सर्वत्र गच्छति इति सर्वत्र गः। वायुः सर्वत्र प्रसरति। अनन्तरं शक्तियुक्तः महान् अस्ति, किन्तु तस्य स्थानं किम्? आकाशः एव। अतः आकाशस्थितः अस्ति वायुः। यथा आकाशस्थितः अस्ति वायुः, तथा एतानि सर्वाणि भूतानि मयि तिष्ठन्ति, मयि सन्ति। अतः श्लोके एव उपमान, पूर्वार्धं तु उपमान वाक्यमस्ति, उत्तरार्धं तु उपमेय वाक्यमस्ति। यथा आकाशस्थितः नित्यं वायुः सर्वत्र गः महान्, तथा सर्वाणि भूतानि मत्स्थानि इति उपधारय। अतः उपमेयमस्ति, मत्स्थानि, सर्वाणि भूतानि मत्स्थानि, नाम मयि तिष्ठन्ति। उपमानम् आकाशस्थितः वायुः, आकाशस्थितः वायुः अस्ति। यथा आकाशस्थितः अस्ति वायुः, तथा सर्वाणि भूतानि मयि तिष्ठन्ति। अनन्तरं वायोः विशेषणमेकम् उक्तं, महान् इति, शक्तियुक्तः इति। सर्वाणि भूतानि अपि शक्तियुक्तानि एव। अतः यद्यपि शक्तियुक्तानि भूतानि सन्ति, मम वशे सन्ति, तानि मयि सन्ति, मयि प्रतिष्ठितानि इति। अतः वायुः उपमानमस्ति, भूतानि उपमेयमस्ति, सर्वाणि भूतानि उपमेयं, वायुः उपमानं। वायुः आकाशे तिष्ठति, आकाशस्थितः अस्ति,
भूतानि भगवती सन्ति। मयि नाम भगवतः वाक्यम्, अतः भगवती सन्ति। मस्थानि तदेव सादृश्यम्। इव इति उपमा वाचकस्थाने यथा तथा इति प्रयोगः अत्र कृतः अस्ति। अतः अत्रापि उपमालङ्कारः विद्यते। अग्रिमश्लोकः तत्रापि वायुं स्वीकृत्य विवरणं करोति। शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात्। अत्र किं वक्तुमिच्छति अथवा निवेदयति भगवान्? ईश्वरः नाम जीवात्मा, जीवः जीवात्मा, जीवः किं करोति? गृहीत्वा संयाति, स्वीकृत्य गच्छति। प्रथमम् एकस्मिन् देहे तिष्ठति, तत् त्यक्त्वा देहान्तरं गच्छति। अतः शरीरम् आप्नोति, एकस्मात् शरीरात् शरीरान्तरं देहान्तरं प्राप्नोति, तस्मात् देहात् पुनः देहान्तरं प्राप्नोति। आरम्भे एव वयं दृष्टवन्तः यथा वासांसि जीर्णानि यथा विहाय इति श्लोकं दृष्टवन्तः। एवमेव यथा मनुष्यः स्वकीयवस्त्रस्य परिवर्तनं करोति, एवं देही देहस्य परिवर्तनं करोति इति। अत्र समानमेव, किन्तु किं वक्तुमिच्छति? यदा एकस्मात् देहात् देहान्तरं गच्छति, गमनसमये इन्द्रियाणि गृहीत्वा गच्छति। इन्द्रियाणि गृहीत्वा गच्छति। एतानि नाम इन्द्रियाणि, एतानि इन्द्रियाणि गृहीत्वा संयाति, गच्छति। यथा एकं शरीरं प्रति प्रविशति, शरीरं प्रविशति, तदा इन्द्रियाणि स्वीकृत्य प्रविशति। शरीरात् यदा बहिर्गच्छति, तदा इन्द्रियाणि स्वीकृत्य बहिर्गच्छति। प्रवेशसमये वा बहिर्गमनसमये वा इन्द्रियाणि स्वीकृत्य ईश्वरः नाम जीवः गच्छति। अतः जीवः इन्द्रियाणि स्वीकृत्य गच्छति। कथमिव? वायुः गन्धान् इव आशयात्। आशयः अत्र पुष्पम्, एकस्थानं, तत्र किमस्ति? गन्धः अस्ति। आशयात् पुष्पात् गन्धान् गृहीत्वा संयाति, गच्छति। कः गच्छति? वायुः। यथा पुष्पात् गन्धान् गृहीत्वा वायुः गच्छति, संयाति, तथा ईश्वरः नाम जीवः
एतानि गृहीत्वा इंद्रियाणि गृहीत्वा संयाति गच्छति। वायुः पुष्पे विद्यमान सुगंधं स्वीकृत्य सर्वत्र गच्छति, गंधं प्रसारयति। यथा अस्माकं कार्यकर्तारः संस्कृत सुगंधं सर्वत्र प्रसारयन्ति, तथा वायुः पुष्पे विद्यमानं सुगंधं स्वीकृत्य गच्छति। एतत्तु प्रसिद्धमस्ति, सर्वे जानन्ति एव। सामान्यं यदा उपमानं ददाति, उपमान वस्तु तु अत्यन्तं प्रसिद्धं भवति, ज्ञातः विषयः भवति। ज्ञातविषयात् अज्ञातविषय सूचनम्। अत्र अलङ्कारस्य उद्देशः कः? ज्ञातः विषयः अस्ति, प्रसिद्धः विषयः अस्ति। यदि तं विषयम् उक्त्वा नूतनं विषयम् अप्रसिद्धं विषयं वदामः, जनानाम् अवगमनं भवति। अतः सामान्यं पाठनसन्दर्भे अपि यदा शिबिरं वयं चालयामः, ज्ञातविषयात् अज्ञातविषयं प्रति गच्छामः। प्रशिक्षणसन्दर्भेषु एषः विचारः तत्र उपस्थापितः भवति। कथम् अस्माकं शैली अस्ति। मम नाम इति प्रथमं वयम् एकस्य विषयस्य निवेदनं कुर्मः। तत्र अभिनयद्वारा यदा कुर्मः, ज्ञातः विषयः भवति। अनन्तरं भवतः नाम इति यदा प्रश्नं पृच्छामः, अनन्तरं यद् अज्ञातविषयः अस्ति, पुनः प्रयत्नेन ते पूर्वं शिबिरसञ्चालकः किम् उक्तवान् तत् स्मृत्वा मनसि निधाय सः वाक्यं वदति, मम नाम इति। अतः सामान्यं यदि एकः विषयः ज्ञातः चेत् अज्ञातविषय अवगमनार्थं ज्ञातविषयः सुलभाय भवति। यदा गणितशास्त्रेषु, गणितपुस्तकेषु वयं पश्यामः, प्रथमं मॉडल सम यच्छन्ति, अनन्तरं तद् आधारीकृत्य भवन्तः साल्व् कुर्वन्तु इति प्रॉब्लम्स् यच्छन्ति। एग्जाम्पल्स् भवन्ति, उदाहरणानि भवन्ति। उदाहरणानि दृष्ट्वा वयं किं कुर्मः? अन्य समस्याः दत्ताः सन्ति, समस्या निवारणार्थं प्रयत्नं कुर्मः। आधारः कः? उदाहरणानि एव आधारभूतानि भवन्ति। अतः अत्र वायोः स्वभावः ज्ञातः विषयः। अतः तं विषयं बोधयित्वा अज्ञातविषयः अस्ति किं जीवः, कारणं प्रत्यक्षरूपेण वयं न पश्यामः। अतः अत्र वायुद्वारा अत्र जीवः किं करोति? इंद्रियाणि गृहीत्वा गच्छति। उपमेयम् अस्ति ईश्वरः, तदेव जीवः। उपमानम् अस्ति वायुः, सादृश्यमस्ति संयाति। ईश्वरः एतानि गृहीत्वा, नाम इंद्रियाणि गृहीत्वा संयाति। वायुः गन्धान् स्वीकृत्य गच्छति, संयाति। कुतः इंद्रियाणि स्वीकृत्य गच्छति? शरीरात्
इन्द्रियाणि स्वीकृत्य गच्छति। वायुः किं करोति? कुतः गन्धान् गच्छति? गन्धान् स्वीकृत्य गच्छति? पुष्पात्, आशयात्। यथा आशयात् वायुः गन्धान् गृहीत्वा याति संयाति, तथा ईश्वरः जीवः शरीरात् एतानि इन्द्रियाणि गृहीत्वा संयाति इति अत्र उपमालङ्कारस्य प्रयोगः कृतः अस्ति। श्लोकत्रये वायुम् आधारीकृत्य विवरणं कृतमस्ति भगवद्गीतायाम्। इतोपि एकः श्लोकः। यथा दीपो निवातस्थो नेङ्गते सोपमा स्मृता योगिनो यतचित्तस्य युञ्जतो योगमात्मनः। अत्रापि वायुसम्बन्धः अस्ति, किन्तु साक्षात् उपमानं तु दीपः अस्ति। योगी किं करोति? चित्तस्य नियन्त्रणं, यतचित्तात्मा इंद्रिय निग्रहणं कृतवान् अस्ति। आत्मनः योगं योगिनः यतचित्तात्मा योगिनः युज्यते, युञ्जतः नियन्त्रणं कृतवान् अस्ति। तदा नाम आत्मनियन्त्रणं यः करोति योगी, तस्य चित्तस्य अथवा मनसः स्थितिः कीदृशी भवेत् इति बोधयितुं भगवान् एव वदति। एतस्मिन् सन्दर्भे सा उपमा स्मृता इति। सा उपमा स्मृता। का उपमा? नाम अत्र एक समान विचारः अत्र अस्ति। प्रसिद्धः तदा वदति, दीपः निवातस्थः दीपः यथा अस्ति तथा। निवातस्थः वातवर्जितः स्थाने, वर्जिते स्थाने यदा दीपः भवति, नाम वायुः एव नास्ति तत्र, नाम वायोः प्रभावः नास्ति, तदा दीपः सम्यक् ज्वलति। तस्य ज्वाला चञ्चलं विना तिष्ठति। निवातस्थः दीपः इव तत् किं करोति? नेङ्गते, न चलति, चञ्चलरहितः भवति। अतः साक्षात् वयं दृष्टवन्तः, प्राचीनकाले तैलदीपः एव, अधुना एव वयं विद्युद्दीपानां प्रयोगं कुर्मः। तैलदीपस्य यदा पश्यामः, ज्वालां पश्यामः, अस्माकं गृहेषु, पूजागृहेषु दीपज्वालनं कुर्मः, तैलदीपस्य ज्वालनं वयं कुर्मः, तदा यदि व्यजनं स्थापयति तदा चञ्चलं भवति। अतः तत्र व्यजनस्य स्थापनं न कुर्मः, निर्वापयामः, तदा
चंचलं विना ज्वाला दीपज्वाला ज्वलति एवमेव तिष्ठति एवमेव मनः चंचलं विना तिष्ठति यः आत्मयोग विषये प्रतिष्ठितः अस्ति इंद्रियाणां निग्रहणं कृत्वा ध्यानपरः अस्ति तस्य मनः चलनं न प्राप्नोति चाञ्चल्यं न अवाप्नोति अतः योगिनः चित्तं चञ्चलरहितं भवति कारणं किं तत्र नियन्त्रितम् अस्ति इंद्रियाणां नियन्त्रणं कृतमस्ति यदि इंद्रियाणां नियन्त्रणं न भवति तदा चञ्चलं मनः किन्तु यदा इंद्रिय निग्रहणं करोति तदा चञ्चलं विना मनः तिष्ठति कथमिव दीपः इव यदि वायुप्रभावः भवति तत्र दीपज्वालनं करोति ज्वाला न तिष्ठति चाञ्चल्यं प्राप्नोति यदि वायोः नियन्त्रणं भवति तत्र किं भवति दीपस्य ज्वाला न चलनं न प्राप्नोति अतः अत्र वायुः यदि न वाति वायोः प्रभावः न भवति तत्र दीपः चञ्चलं विना ज्वलति एवमेव आत्मयोग विषये आत्मनः योगं यः अनुसरति तस्य मनः तस्य चित्तं निश्चलं भवति अतः अत्र योगिनः चित्तम् उपमेयमस्ति उपमानं दीपः अस्ति योगी तु इंद्रिय निग्रहणं कृतवान् अस्ति दीपः निवातस्थः दीपः अस्ति तदा सादृश्यम् अस्ति चञ्चलरहितं निश्चलं सादृश्यमस्ति यथा तथा इति प्रयोगः कृतः तदेव उपमावाचकम् अस्ति एवं गभीरं विषयं प्रतिपादयितुं तत्र तत्र उपमालङ्कारस्य प्रयोगः भगवद्गीतायां भगवता कृतः अस्ति अतः अलङ्कारदृष्ट्या अहम् उक्तवान् वेदान्तदृष्ट्या वेदान्तविचारः मया न कृतः अत्र अस्माकम् उद्देशः तु अलङ्कारस्य परिचयः एव अतः अलङ्कारपरिचयदृष्ट्या उपमालङ्कारप्रयोगः गीतायां कथम् अस्ति इति वयं दृष्टवन्तः एवं बहवः श्लोकाः सन्ति यदि अवकाशः अस्ति तत् पश्यामः अग्रिमवर्गेषु उपमालङ्कारं वयं दृष्टवन्तः अन्यान् अलङ्कारान् अपि पश्यामः मुख्यभूत अलङ्काराणां परिचयं वयं प्राप्नुमः यथाशक्ति वयं यथा समयं
सोदाहरणम् अन्य अलङ्काराणां परिचयं प्राप्नुमः। भवन्तः यदा भगवद्गीतां पठन्ति ततः परम् अलङ्कारदृष्ट्या विशिष्य उपमालङ्कारदृष्ट्या परिशीलयन्तु। तदा अलङ्कारस्य विषयः दृढतया अस्माकं मनसि तिष्ठति। अनन्तरं व्याख्यानं सर्वं पश्यामः। वेदान्तविचारदृष्ट्यापि अस्माकम् अवगमनं भवति। ज्ञातविषयतः अज्ञातविषयं प्रति यदा गच्छामः अज्ञातविषयः अपि ज्ञातविषयः भवति। तदर्थं प्रयत्नं कुर्मः। धन्यवादः। वदतु संस्कृतं, जयतु भारतं। नमस्कारः।